वेलकम टू ईपीजी पाठशाला ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति वैयाकरण सिद्धांत लघुमञ्जूषां समाश्रित्य यत् पञ्चदशं पत्रं वर्तते तत्र षष्ठी चानादरे यतश्च निर्धारणम् इति सूत्रद्वये विचारः इत्यंशम् आश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, षष्ठी च आदरे इति सूत्रविचारः, जगदीशरीत्या यतस्य निर्धारणम् इति सूत्रार्थविचारः, तन्निराकरणपूर्वकं नागेशमतरीत्या सूत्रार्थविचारः, नागेश सिद्धांतरीत्या निर्धारण विभक्त्यर्थः, पाठस्य सारः इत्येते अंशाः मुख्यतां वहन्ति अस्मिन् पाठे। आदौ प्रस्तावना रूपेण किञ्चित् प्रोच्यते। अतीते पाठे गोषु दुह्यमानासु गतः ब्राह्मणेष्वधीयानेषु गतः इत्यत्र लक्षकत्वस्य विशेषणी विश्रान्तिः प्रोक्ता। वस्तुतः क्रियायां किल विश्रान्तिर्भवेत् लक्षकत्वस्य, कथं तत्र विशेषणे विश्रान्तिः इति चेत्, नाम ब्राह्मणाद् विश्रान्तिः इति चेत् तत्र शिखीध्वस्तः इति न्यायं समाश्रित्य विशेष्ये बाधे सति विशेषणे विश्रान्तिर्भवति तद्वत् प्रकृतेऽपि। एवं यस्य च भावेन भावलक्षणम् इति सूत्रप्रवृत्तौ काचन व्यवस्था कृत, ततः विवाहे नान्दीमुखं कुर्यात्, राहूपरागे स्नायात् इत्यादौ अधिकरणसप्तमी एव न तु सत्सप्तमी इति विचारः। तस्मिन् दृष्टे परावरे इति मन्त्रे अधिकरणे सप्तमी अथवा निमित्ते सप्तमी इति वक्तव्यं, न तु जगदीशतर्कालङ्काररीत्या सत्सप्तमी। अत्र प्रामाण्येन शाङ्करभाष्यादिग्रन्थाः प्रदर्शिताः, एवम् आद्याः अंशाः अतीते पाठे चर्चिताः। सम्प्रति अद्यतनपाठस्य उपोद्घातत्वेन किञ्चिदिव प्रोच्यते। अद्यतने पाठे षष्ठी चानादरे इति सूत्रस्य लघुव्याख्यानं, ततः परं लघुमञ्जूषारीत्या एतत् सूत्रार्थविचारः, यतश्च निर्धारणम् इति सूत्रस्य लघु व्याख्यानं, ततः लघुमञ्जूषारीत्या तदर्थविचारः, अत्र जगदीशतर्कालङ्कारमतनिराकरणं, नागेशसिद्धान्तरीत्या निर्धारणविभक्त्यर्थविचारः, अन्ते पाठस्य सारः इत्येते अंशाः अत्र प्रस्तोष्यन्ते पाठे। षष्ठी चानादरे इति सूत्रस्य लघुव्याख्यानम् आदौ क्रियते। अष्टाध्याय्यां द्वितीयाध्यायस्य तृतीये पादे अष्टत्रिंशत्तमं सूत्रमिदं षष्ठी चानादरे इति। अत्र सप्तम्यधिकरणे च इति सूत्रात् सप्तमी इति पदम् अनुवर्तते। यस्य च भावेन भावलक्षणम् इति सम्पूर्णं सूत्रम् अनुवर्तते। अनादरः इति वर्तते तिरस्कारः इत्यर्थः। यथा रुदति रुदतो वा प्राव्राजीत् इति, नाम रुदन्तं पुत्रादिकं परित्यज्य संन्यस्तवान् इत्यर्थः। अत्र विवरणम् अग्रे किञ्चित् दीयते। यस्य च भावेन भावलक्षणम् इति सूत्रस्य प्रवृत्ति तो यद्यद् निमित्तम् अपेक्ष्यते तत् सर्वं निमित्तम् अस्यापि सूत्रस्य प्रवृत्तौ अपेक्ष्यते, अधिकतया अनादरः इत्यर्थस्य प्रतीतरपि अत्र भवति। एतावत् अनादराधिक्ये भावलक्षणे षष्ठीसप्तम्यौ स्तः। गोषु दुह्यमानासु
ఇవ అత్ర రోదనేన భావేన పరివ్రజనం లక్ష్యతే. పూర్వ ఉదాహరణ ఉక్తం రుదతి రుదతో వా ప్రావ్రాజీత్. నమ జ్ఞాతక్రియా భవతి పుత్రాదీనాం రోదనం తయా రోదనక్రియయా పరివ్రజనక్రియా లక్ష్యతే. కేవలం భావలక్షణం ఇది స్వీక్రియతే చేత్ సప్తమీ ఏవ స్యాత్. అనాదరాధిక్యే భావలక్షణే తు సప్తమీ తయా సాకం షష్ఠీ చ. ఇదానీం రుదతి రుదతో వా ప్రావ్రాజీత్ ఇతి రుదిర్ అశ్రు విమోచనే ఇతి ధాతు. తస్మాద్ధాతో వర్తమానే లటి తస్య స్థానే లటః శతృశాన చ వప్రథమా సమానాధిగణే సూత్రేణ శత్రు ఆదేశే రుదన్ రుదంతౌ రుదంతః. తత్ర షష్ఠీ ఏకవచనే రుదతః సప్తమి ఏకవచనే రుదతి. అనయా రీత్యా షష్ఠీ సప్తమి ఇత్యుభయమపి అత్ర ప్రవర్తతే. రుదంతం పుత్రాదికం పరిత్యజ్య సన్యస్తవాన్ ప్రవ్రజనం పరివ్రజనం నామ సన్యాస స్వీకారః ఇత్యర్థః. ఇదం కథం జ్ఞాయతే ఇత్యుక్తే కేనచిత్ కస్యచిత్ గృహం ప్రతి గతం తస్మిన్ సమయే పుత్రాదయః నామ పత్నీ పుత్రః పుత్రీ ఏవమాదయః గృహే పరివారి ఏ సదస్యాః తే సర్వేపి రుదంతః ఆసన్. కిమర్థమేతే రుదంతి ఇతి విచారణాయ అనయా రోదనక్రియయా జ్ఞాతం కిమితి గృహస్య స్వామీ యః భవతి సః ప్రావ్రాజీత్ ఇతి. అత్ర ప్రా ఇత్యుపసర్గపూర్వక వ్రజగతౌ ఇత్యస్మాద్ధాతోః లుంగ్లకారే ప్రథమపురుషేకవచనే ప్రావ్రాజీత్ ఇతి రూపం. రుదతి రుదతో వా ప్రావ్రాజీత్ అత్ర లఘుమంజూషాకారాః ఏం వదంతి. రుదతి రుదతో వా ప్రావ్రాజీత్ ఇత్యత్ర జ్ఞాప్య జ్ఞాపక భావః షష్ఠీ సప్తమ్యోః అర్థః. రుదతి ఇతి యా సప్తమి రుదతః ఇతి యా షష్ఠీ తయోర్ద్వయోరపి విభక్త్యోః జ్ఞాప్య జ్ఞాపక భావః అర్థః. ధాతోశ్చ ప్రావ్రాజీత్ ఇత్యత్ర ప్రపూర్వక వ్రజధాతోః అనాదర విశిష్టం ప్రవ్రజనం అర్థః. అత్ర షష్ఠ్యాది తాత్పర్య గ్రాహకం. షష్ఠ్యాది ఇత్యత్ర ఆదిశబ్దేన సప్తమ్యాః గ్రహణం. తథా చ రుదతి ఇత్యత్ర యా సప్తమీ రుదతః ఇత్యత్ర యా షష్ఠీ అనయోర్ద్వయోః తాత్పర్యగ్రాహకత్వం వర్తతే. అనాదరశ్చ ప్రత్యాసత్య పుత్రాది విషయకః ఏవ. నమ గృహస్వామీ సన్యాసాశ్రమం స్వీకృతవాన్ ఇత్యుక్తే కుతః స్వీకృతవాన్. అనాదరః అనాదరః కస్య విషయే ఇత్యుక్తే పుత్రాదీనాం విషయే. నమ ఏ తస్య సంబద్ధాః భవంతి పుత్రాదయః కదాచిత్ పుత్రాదయః కదాచిత్ పత్ని కదాచిత్ మిత్రాణి కదాచిత్ కేచన బాంధవాః తః పుత్రాది విషయకః ఏవ అనాదరః నతు తటస్థానాం విషయే. వైశిష్ట్యం చ సామానాధికరణ్య స్వోత్తరకాలికత్వం ఏవం చ రోదనకర్తృక పుత్రాది జ్ఞాప్యం అనాదర విశిష్టం ప్రవ్రజనం ఇది బోధః. పునరపి పఠామి వదామి. ఏవం చ రోదనకర్తృక పుత్రాది జ్ఞాప్యం అనాదర విశిష్టం ప్రవ్రజనం ఇది బోధః. ఆయాతి రుదతి రుదతో వా ప్రావ్రాజీత్ ఇత్యస్మాద్ వాక్యాత్. అత్ర న్యాసకారః అభిప్రయతి నమ కాశికావృతేః వ్యాఖ్యాతం. కిమర్థం పునరిదం యావత నిర్ధార్యమాణః అవయవః సముదాయ అంతర్భూతః. తత్ర యదా సముదాయస్య అధికరణత్వం వివక్ష్యతే తదా సప్తమీ సిద్ధైవ యథా వృక్ష
क्षे शाखा इति। यदा तु अवयवावयविभावः सम्बन्धः तदा षष्ठी यथा वृक्षस्य शाखा इति प्रश्नः कृतः न्यासग्रन्थे। समाधानमुक्तं सत्यमेतत् प्रपञ्चार्थं वचनम् इति। नाम प्रष्टुः आशयः कः इत्युक्ते इदं सूत्रं मास्तु, षष्ठीचानयसूत्रं मास्तु। अनेन सूत्रेण किं विधीयते? षष्ठी विभक्तिः सप्तमी विभक्तिश्च। यावता निर्धार्यमाणः अवयवः समुदायान्तर्भूतः तत्र यदा समुदायस्यधिकरणत्वं विवक्ष्यते तदा सप्तमी सिद्धैव, यथा वृक्षे शाखा। यदा तु अवयवाभावसम्बन्धः तदा षष्ठी यथा वृक्षस्य शाखा इति चेत् अङ्गीकृतं प्रपञ्चार्थमिदं वचनम् इत्युक्तम्। अत्र लघुमञ्जूषाकाराः नृणां नृषु वा द्विजः श्रेष्ठः इत्यादौ यतश्च निर्धारणम् इति सूत्रेण षष्ठी सप्तम्यौ। यतः स्वेतरेभ्यः स्वघटितसमुदायघटकेभ्यः व्यावृत्तेन धर्मेण समुदायात् एकदेशस्य जातिगुणक्रियासंज्ञाविशिष्टस्य पृथक्करणरूपं निर्धारणं ततः षष्ठी सप्तम्यौ स्तः इति तदर्थः। पृथक्करणञ्च व्यावृत्तधर्मप्रकारज्ञानविषयीकरणम् अस्ति च नराणां विप्रः श्रेष्ठः इत्यादौ विप्रत्वादिविशिष्टस्य विप्रघटितनरसमुदायघटकविप्रेतरव्यावृत्तश्रेष्ठत्ववत्तया प्रतीतिः। एवञ्च निर्धारकधर्मनिर्धारण अवध्योः व्यावृत्तत्वाख्यसम्बन्धः निर्धारणविभक्तेरर्थः इति केषाञ्चिन्मतम् अत्र लघुमञ्जूषायां प्रदर्शितम्। आसां पङ्क्तीनाम् अर्थः विवरीते। व्यावृत्तत्वं निर्धारणं, निर्धारणनाम किम् इत्युक्ते व्यावृत्तत्वं, तदेव विभक्त्यर्थः। नाम तर्कालङ्काराणां मते, जगदीशतर्कालङ्काराणां मते निर्धारणशब्दार्थः कः इत्युक्ते व्यावृत्तत्वं। नाम निर्धारणविभक्त्यर्थः कः इत्युक्ते व्यावृत्तत्वं। तन्निराकरणाय, नाम जगदीशतर्कालङ्काराणां मतनिराकरणाय यतः इत्यादिः ग्रन्थः प्रवृत्तः। इदानीं समन्वयः क्रियते। स्वेदरेभ्यः इत्यत्र स्वं विप्रः, तदितरे क्षत्रियादयः तेभ्यः इत्यर्थः। स्वेतरेभ्यः स्वं विप्रः, स्वस्मात् इतरे क्षत्रियादयः तेभ्यः स्वेतरेभ्यः। स्वघटितसमुदायघटकेभ्यः इत्युक्तम्। अत्र पुनः स्वं विप्रः, तद्घटितः समुदायः इत्युक्ते सर्वेषां नराणां समुदायः, तद्घटकेभ्यः, तद्घटकाः सर्वेपि भवन्ति, क्षत्रियादयः सर्वेपि। व्यावृत्तेन धर्मेण इत्युक्ते समुदायवृत्तिभेदप्रतियोगिश्रेष्ठत्वादिना धर्मेण, यतः समुदायात्, नाम यस्मात् समुदायात् एकदेशस्य अर्थात् विप्रादेः जातिगुणक्रियासंज्ञाविशिष्टस्य पृथक्करणं यतः समुदायात् ततः षष्ठी सप्तमी च प्रवर्तेते इति नागेशस्य आशयः। एवञ्च अत्र पृथक्करणं नाम भिन्नदेशेषु स्थापनम् इति नार्थः। लोके प्रायः पृथक्करणनाम किम् इत्युक्ते भिन्नदेशस्थापनं। प्रकृते तु व्यावृत्तधर्मप्रकारज्ञानविषयीकरणं पृथक्त्वं नाम। व्यावृत्तः भेद प्रतियोगी च यो धर्मः श्रेष्ठत्वादिरूपः धर्मः, तत्प्रकारकं ज्ञानम् इत्युक्ते
नाम श्रेष्ठत्व यत्र प्रकारतया ज्ञाने वर्तते इत्युक्ते श्रेष्ठत्ववान् अयम् इत्याकारकं ज्ञानम् तद्विषयीकरणम् इत्यर्थः पृथक्करणं नाम एवञ्च निर्धारकः श्रेष्ठत्वादिधर्मः तदवधिः नृसमुदायः तयोः नाम निर्धारक निर्धारण अवध्योः व्यावृत्तत्वाख्य सम्बन्धः व्यावृत्तत्वम् इति नाम्ना प्रथितः सम्बन्धः षष्ठी सप्तमी इति द्वयोः विभक्त्योः अर्थः इति अत्र नरादिपदञ्च कुत्र नराणां नरेषु वा ब्राह्मणश्रेष्ठः इत्यादौ सामान्यरूपेण विप्रेतरनरादिघटितसमुदायोपस्थापकं नाम सर्वेष्वपि सामान्यधर्मः नरत्वरूपो धर्मः वर्तते तद्रीत्या अत्र स्वीकर्तव्यमिति तद्व्यावृत्तश्रेष्ठत्ववान् अयं ब्राह्मणः इति क्रमेण बोधः एवं सर्वत्रापि जातविषये वा जाति गुण क्रियासंज्ञाविषये सर्वत्रापि एवमेव नराणां क्षत्रिये शौर्यम् इत्यत्र क्षत्रियेतरनरघटितसमुदायव्यावृत्तं क्षत्रियवृत्तिशौर्यम् इति बोधः भवति अत्र पुनः जगदीशतर्कालङ्काराः न च नरस्य क्षत्रियः शूरः इत्यपि स्यात् पाणिपादस्य पाणिः पवित्रम् इत्यत्र इव अन्यत्राप्येकवचनस्य निर्धारणार्थकत्वे क्षत्यभावात् अत एव द्वन्द्वस्सामासिकस्य च इति गीतापि सङ्गच्छते इति जगदीशतर्कालङ्काराणां पङ्क्तिः शब्दशक्तिप्रकाशिकायां दृश्यते अत्र किञ्चित् विस्तरेण उच्यते यतश्च निर्धारणम् इति सूत्रस्य उदाहरणे यानि वयं पश्यामश्चेत् नराणां नरेषु वा ब्राह्मणश्रेष्ठः एवं गवां गोषु वा कृष्णा बहुक्षीर छात्राणां छात्रेषु वा मैत्रः पटुः गच्छतां गच्छत्सु वा धावन् शीघ्रः इत्यादीनि यानि उदाहरणानि सन्ति सर्वत्रापि निर्धारणविभक्त्यन्तं पदं बहुवचने एव श्रूयते नराणां नरेषु एवं छात्राणां छात्रेषु गवां गोषु इति अत्र प्रश्नः नरस्य क्षत्रियः शूरः इति कुतो न भवति यतोहि अत्रापि नर इति शब्दः वर्तते यतस्य निर्धारणमिति सूत्रेणैव षष्ठीविभक्तिर्भवति किन्तु एकवचनं क्रियते भवद्भिस्तु नराणां विप्रः श्रेष्ठ इति बहुवचने कृतं नरस्य इत्यपि स्यात् इति चेत् अङ्गीकृतं तेन सत्यं पाणिपादस्य पाणिः पवित्रम् इति प्रयोगः अस्ति पाणी च पादौ च एतेषां समाहारः पाणिपादम् एतावत् किं जातं पाणिपादम् इति शब्दः समुदायवाचकः तत्र एकवचनान्तप्रयोगः वर्तते तद्रीत्या पाणिपादस्य इत्युक्ते पाणि पाण्योः पादयोश्च यः समुदायः तद्रीत्या नरस्य इत्युक्ते नराणां समुदायः अतः पाणिपादस्य पाणिः पवित्रम् इत्यत्र यथा एकवचनस्य साधुत्वं भवति निर्धारणार्थकत्वं प्रतीयते तद्रीत्या अत्रापि नरस्य क्षत्रियः शूद्रः इति कथने नास्ति किञ्चित् बाधकम् इत्युक्त्वा अत एव द्वन्द्वसामासिकस्य च इति भगवद्गीता अपि सङ्गच्छते भगवद्गीतायां सामासिकस्य इत्युक्ते समासानां समूहः यः वर्तते तस्य समूहस्य इत्यस्मिन् अर्थे वस्तुतः अत्र निर्धारणार्थे षष्ठी तर्हि द्वन्द्वसामासिकानां च इति भवेत् नराणाम् इतिवत्
छात्राणाम इतिवत गवाम इतिवत किंतु एकवचनम श्रूयते किं कारणम इत्युक्ते निर्धारणार्थकत्वे एकवचनान्तस्यापि प्रयोगस्य साधुत्वं भवत्येव इत्यत्र भगवद्गीतापि प्रमाणम् इत्येवं रीत्या जगदीशतर्कालङ्कारैः शब्दशक्तिप्रकाशिकायां प्रोक्तम् तन्मतम् अत्र निराक्रियते श्रीमता नागेशोपाध्यायेन. नागेशोपाध्यायः वदन्ति उद्भूतावयवभेदविवक्षया तद्विषये बहुवचनमेव साधु. तद्विषयं निर्धारणविषये बहुवचनमेव साधु स्पष्टञ्चेदं कारके इति सूत्रे भाष्ये नाम निर्धारणविभक्तिन्तं पदं बहुवचनान्तमेव इत्यत्र कारकेतसूत्रस्थं भाष्यं प्रमाणं. तत्र हि निर्धारणे कारकेष्विति ब्रूयात् इत्युक्तं मिदचोऽन्त्यात् परः इत्यादिस्तु सौत्रः प्रयोगः. द्वन्द्वसामासिकस्य च इत्यत्र समूहे अचित्त हस्तिधेनोष्ठक् इति ठक् समाससमूहस्य मध्ये अहं द्वन्द्वः इत्यर्थः इति केचित् इति लघुमञ्जूषाकाराणां पङ्क्तयः सन्ति. सम्प्रति आसां पङ्क्तीनाम् अर्थः विवरिष्यते. उद्भूतावयवभेदविवक्षया इत्युक्तम्. उद्भूतावयवभेदः नाम अवयवगतसङ्ख्यायाः समुदाये आरोपः. यथा शतं फलानि इति वक्तव्यं वा शतानि फलानि इति वक्तव्यं वा इति चेत् उभयं साधु. यत्र अवयवगतसङ्ख्यायाः समुदाये आरोपः क्रियते तदानीं शतानि फलानि इति बहुवचनान्तप्रयोगः शतानि इत्यस्य. यदा तु उद्भूतावयवभेदस्य विवक्षा नास्ति नाम अवयवगतसङ्ख्यायाः विवक्षा नास्ति शतं फलानि इति उभयमपि प्रामाणिकमेव. तद्रीत्या प्रकृते उद्भूतावयवभेदो नाम अवयवगतसङ्ख्यायाः समुदाय आरोपः. तद्विवक्षया नाम उद्भूतावयवभेदविवक्षया निर्धारणविभक्तिविषये बहुवचनान्तप्रयोग एव साधुः. कुतः इत्युक्ते किमपि नास्ति, साधारणा युक्तिः. निर्धारणस्य अनेकविषयत्वात् कुतः इत्युक्ते नराणाम् अनेके नराः, एवं छात्राणां नैके, गावः नैकाः अतिहेतोः निर्धारणस्य अनेकविषयत्वात् न्यायसिद्धोऽयम् अंशः. नाम निर्धारणविभक्त्यन्तं पदं सर्वदा बहुवचनान्तमेव भवति इति न्याय साधारणतः अयम् अङ्गीकर्तव्यम् एव. अत्र प्रमाणमुक्तं कारके इति सूत्रभाष्यप्रामाण्यादिति. अत्र कारके इति सूत्रे यः कारकशब्दः अस्ति अयं क्रियावाचकः. नाम कारकं नाम क्रिया इत्यर्थः. सप्तम्याः विषयत्वमर्थः तथा च कारके नाम क्रियाविषये इत्यर्थः. निर्धारणार्थकत्वं स्वीक्रियते चेत् कारकेषु इति बहुवचनान्तप्रयोगः कर्तव्यः स्यात्. गतः कारके इति सूत्रे कारकपदं क्रियावाचकं तथा च क्रियाविषये इत्यर्थः. अति एकवचनान्तप्रयोगः भवति, न तु निर्धारणार्थे अत्र सप्तमी. तथा भवति चेत् कारकेषु सप्तमी बहुवचनान्तप्रयोगे एव स्यात्. अनेन भाष्येण निर्धारणविभक्त्यन्तं पदं सर्वदा बहुवचने एव भवति इति कण्ठतः प्रोक्तं श्रीमत पतञ्जलिमहाशयेन. तर्हि भवदुक्तं सत्यं भोः, नाम निर्धारणविभक्त्यन्तं पदं सर्वदा बहुवचनान्तमेव भवति, अङ्गीक्रियते. तर्हि मिदचोऽन्त्यात् परः इति सूत्रम्. अचामध्येयः अन्त्यः इति अर्थः वर्ण्यते. सूत्रे तु मित् अचः अन्त्यात् परः, अचः इति निर्धारणे षष्ठी इति व्याख्या. अत एव वृत्तावपि अचां मध्येयः अन्त्यः अचाम् इति वृत्तौ बहुवचनान्तं श्रूयते. सूत्रे तु एकवचनान्तप्रयोगः कथमिदम् इति चेत् सौत्रत्वात् अत्र एकवचनान्तप्रयोगः साधुर्भवति. सौत्रत्वात् नाम व्यत्ययो बहुलम् इति सूत्रम्.
नाम व्याकरणे यानि सूत्राणि तानि सर्वाणि भी छन्दोवत् सूत्राणि भवन्ति इति नाम वेद तुल्यता अत्र वर्तते वेदवाक्य तुल्यता तेन किं भवति व्यत्ययः तत्र कथम् इत्युक्ते लिंग व्यत्ययः वचन व्यत्ययः विभक्ति व्यत्ययः इत्येवं रीत्या व्यत्ययः अत्रापि नम बहुवचनान्ते प्रयोगे कर्तव्ये मिदचाम अन्त्यात् परहित बहुवचनान्ते प्रयोगे कर्तव्ये व्यत्ययो बहुवचन सीमानुसारेण अत्र एकवचनान्त प्रयोगः कृतः एवमेव अचोन्त्यादिति अत्रापि एवमेव अचा मध्येयः अन्त्यः सूत्रे अचैतेकवचनं वृत्तौ तु अचाम् इति कथमिदम् इत्युक्ते सौत्रत्वा नाम व्यत्ययो बहुवचनम् एवमेव एचैघ्रस्वादेशे आदिश्यमानेषु इति एच वृत्तौ बहुवचनान्तत्वेन सूत्रे तु एकवचनं कथम् इत्युक्ते अत्र सर्वत्रापि सौत्रत्वात् एकवचनम् इति एवं स्थिते भगवद्गीतायां श्लोकः अयं सुप्रसिद्धः वर्तते यथा अक्षराणामकारोऽस्मि द्वन्द्वस्सामासिकस्य च अहमेवाक्षयः कालः धाताहं विश्वतो मुखः इति तत्र अहं सर्वेषाम् अक्षराणां मध्ये अकारोऽस्मि नाम आद्यः अस्मि अक्षराणां मध्ये अकारः यथा आद्यः भवति तद्रीत्या अहं सर्वेषां मध्ये आद्योऽस्मि एवं समासः चतुर्विधः केषाञ्चिन्मते केषाञ्चिन्मते षड्विधः किन्तु सर्वेषां समासानपेक्षया कः प्रधानभूतः इत्युक्ते द्वन्द्वः कुतः इत्युक्ते प्रसङ्गात् अत्र उच्यते पूर्वपदार्थप्रधानः अव्ययीभावः उत्तरपदार्थप्रधानः तत्पुरुषः अन्यपदार्थप्रधानः बहुव्रीहिः उभयपदार्थप्रधानः द्वन्द्वः नाम समासः इत्युक्ते प्रायेण पदद्वयं भवति तत्र पूर्वपदार्थस्यैव प्राधान्यम् उत्तरपदार्थस्यत्र प्राधान्यं नास्ति तत्र अव्ययीभावसमासः तत्पुरुषे कथं भवति पदद्वयं वर्तते किन्तु पूर्वपदार्थस्य प्राधान्यं नास्ति उत्तरपदार्थस्यैव प्राधान्यं बहुव्रीहौ तु पूर्वपदार्थस्यापि प्राधान्यं नास्ति उत्तरपदार्थस्य प्राधान्यं नास्ति अन्यपदार्थस्य प्राधान्यं केवलं द्वन्द्वे एव उभयपदार्थप्रधानो द्वन्द्वः नाम श्रूयमाणं यत् पदद्वयम् उभयोरपि पदयोः अत्र प्राधान्यं भवति इति हेतोः व्याकरणशास्त्ररीत्यापि द्वन्द्वस्य तत्र प्राधान्यं वर्तते इतरेषां समासानपेक्षया तदेव गीताचार्येण श्रीकृष्णपरमात्मनापि उक्तं द्वन्द्वस्सामासिकस्य च इति अत्र सामासिकस्य इति प्रयोगः वर्तते नाम समासानां समूहः इत्यर्थे अचित्तहस्तिधेनोष्ठक् इति सूत्रेण समासशब्दात् ठक् प्रत्ययः ककारसम्बन्धलोपः ठस्येक इति सूत्रेण ठस्य स्थाने इकादेशः तद्धितेष्वचामादिसूत्रेण आदिवृद्धिः सामास इक यस्य चकारलोपे सामासिक इति पदं निष्पद्यते नाम समासानां समूहः इत्यर्थः अत एव समाससमूहस्य इति भाष्यम् एवं स्थिते सामासिकस्य इत्यत्र समास इति प्रातिपदिकात् तद्धितः स्वार्थे इकण् प्रत्ययः इति कृष्णकान्तटीकायाम् उक्तं कृष्णकान्तटीका नाम शब्दशक्तिप्रकाशिकायाः काचन टीका तत्र किमुक्तं सामासिक इत्यत्र इक इति श्रूयते किल किमपि नास्ति समास इति प्रातिपदिकं तस्मात् स्वार्थे इकण् प्रत्ययः इति तद्रीत्या कथनं न युज्यते इकण् इति प्रत्ययः नास्त्येव अतः तदुक्तं दोष एव भवति अत्र लघुमञ्जूषाकारः एतावत्पर्यन्तं केचिन्मतरीत्या निर्धारणविभक्त्यर्थः विचारितः परेतु अत्र न सूत्रस्वारस्यम् अनिर्धारणे इति सूत्रेण
निर्धारणस्य विभक्त्यर्थ घटकत्व बोधनात् तस्मात् यतः स्वसजातीय घटित समुदायात् एकदेशस्य ज्यात्यादिभिः पृथक्करणं निर्धारणं ततः षष्ठी सप्तम्यौ इत्यर्थः सूत्रस्य निर्धार्यमाण निर्धारण अवध्योः परस्परं अन्वयः निर्धारणावधि स्वेतर समुदाय घटक व्यावृत्त कर्णक निर्धारण विषय विषयी भावः अवयवावय विभाव रूपस्य संबंधः विभक्त्यर्थः नृसमुदायावधिक द्विजेतर व्यावृत्त श्रेष्ठत्व कर्णक निर्धारण विषये नृसमुदाय वयवः द्विजः श्रेष्ठः इति बोधः संसर्ग घटकानां च श्रेष्ठत्वमेव इत्येवं लघुमञ्जूषाकाराणां पंक्तेः विवरणं दीयते केचन मते अभाव प्रतियोगित्व रूपं व्यावृत्तत्वं विभक्त्यर्थः इति पूर्वं प्रतिपादितं विभक्त्यर्थः का इत्युक्ते व्यावृत्तत्वं निर्धारण विभक्त्यर्थः व्यावृत्तत्वं नाम किं रूपमिदं इत्युक्ते अभाव प्रतियोगित्व रूपं व्यावृत्तत्वं नाम उदाहरणार्थं छात्राणां छात्रेषु मैत्रः पटुः इति वर्तते नाम मैत्रे पटुत्व रूपः व्यावर्तक धर्मः यः वर्तते सः धर्मः इतरेषु छात्रेषु नास्ति तदेव अभाव प्रतियोगित्व रूपं व्यावृत्तत्वं विभक्त्यर्थः इति प्रतिपादितं केचन मते तन्ना तर्हि निर्धारण विभक्त्यर्थः कः इत्युक्ते नागेशस्य परमसिद्धान्तः विषय विषयि भावः अवयवावयविभावश्च निर्धारण विभक्त्यर्थः इति अत्र नाम केचित्तु इति कल्प्यं न तु स्वसिद्धान्ते न सूत्रस्वारस्यम् अत्रापि सूत्रपदेन न निर्धारणी इति सूत्रमेव गृह्यते न तु प्रकृतत्व यतस्य निर्धारणसूत्रं न गृह्यते निर्धारणे या षष्ठी सा न समस्यते इति तदर्थः तदर्थः नाम न निर्धारणी इति सूत्रस्य अर्थः उदाहरणं नृणां द्विजः श्रेष्ठः अत्र यथा राज्ञः पुरुषः राजपुरुषः षष्ठी षष्ठीविभक्त्यन्दं पदं सुबन्तेन सह समस्यते राज्ञः पुरुषः राजपुरुषः तद्रीत्या नृणां द्विजः नृद्विजः इति भवेत् तथा न भवति कुतः न निर्धारणे निर्धारणे या षष्ठी सा न समस्यते इति अस्ति निषेधः इति हेतुः परे तु पक्षे सम्बन्धद्वयं निर्धारण विभक्त्यर्थः पूर्वमुक्तं किं तत् सम्बन्धद्वयम् इत्युक्ते विषयविषयिभावः अवयवावयविभावस्य निर्धारण विभक्त्यर्थः इति निर्धारण अवधिः यः स्वेतरसमुदायघटकः क्षत्रियादिः इति अत्र नाम स्वेतरसमुदायघटकः इत्यत्र स्वं विप्रः तद्व्यावृत्तकर्णकं यन्निर्धारणं तद्विषयः इत्यर्थः अवयव अवयविभावश्च अत्र विभक्त्यर्थः भवति नृशब्दार्थः अवयवी अवयवी नाम समुदायः नाम नराणां नरेषु इति छात्राणां छात्रेषु एवं गच्छतां गच्छत्सु गवां गोषु इत्येवं नृशब्दार्थो वा गोशब्दार्थो वा छात्रशब्दार्थो वा गच्छत् शब्दार्थो वा अवयवी भवति अवयवः विप्रः यथा नाम आद्ये वाक्ये विप्रः अनन्तरवाक्ये तु कृष्ण बहुक्षीर इति कृष्णा गौः भवति तदनन्तरे मैत्रः इत्येवं रीत्या अवयवः भवति विप्रः नृसमुदायावधिक द्विजेतरव्यावृत्त श्रेष्ठत्वकर्णक निर्धार्यमाण विषयः नृसमुदायावयवः द्विजः श्रेष्ठः इत्येवं रीत्या अत्र शब्दबोधः भवति अत्र श्रेष्ठत्वोपपादनेन बोधे संसर्गमध्ये तत्प्रवेशः अनया रीत्या अस्मिन् पाठे एते अंशाः विचारिताः सन्ति इति पुनः स्थूलतः उच्यते
षष्ठी चाणादरे इति सूत्रस्य लघु व्याख्यानम् तदनन्तरं लघुमञ्जूषारीत्या तत्सूत्र व्याख्यानम् ततः परं यतश्च निर्धारणम् इत्यत्र मञ्जूषारीत्या सूत्रार्थ विचारः एवं प्राचीनमतरीत्या च व्यावृत्तत्वाख्यसम्बन्धः निर्धारणविभक्त्यर्थः इति केषाञ्चन मतम् एवं निर्धारणविभक्त्यन्तं पदं सर्वदा बहुवचनान्तमेव भवति न तत्र एकवचनं नापि द्विवचनम् अस्मिन् प्रसङ्गे जगदीशतर्कालङ्काराणां मतमपि निराकृतं भवतु तर्हि निर्धारणविभक्त्यन्तं पदं सर्वदा बहुवचनान्तमेव भवति चेत् मिदचोन्त्यात् परः इत्यत्र अचहि निर्धारणे षष्ठी कथम् एकवचनान्तत्वम् एचैघ्रस्वादेशे एचहि निर्धारणे षष्ठी कथमेकवचनान्तत्वम् अचोन्त्यादिटि अचहि निर्धारणे षष्ठी तत्र बहुवचनान्तेन कथमेकवचनान्तत्वम् इत्युक्ते सौत्रत्वात् तत्र साधुत्वमुक्तम् परे तु मतरीत्या विषयविषयीभावः अवयवावयविभावश्च निर्धारणविभक्त्यर्थः इति परमसिद्धान्तः नागेशस्य प्रस्तुतः एवं रीत्या अस्मिन् पाठे नैके अंशाः चर्चिताः इति शम्।